देवाय नमः ओम महतो देवाय नमः ओम भवस्य देवस्पते नमः ओम सर्वस्य देवस्पते नमः ओम ईशानस्य देवस्पते नमः ओम विष्णुदेव देवस्पते नमः ओम रुद्रस्य देवस्पते नमः ओम गुरुस्य देवस्पते नमः ओम भीमस्य देवस्पते नमः ओम महतो देवस्य पत्ने नमः नानाविध परिमलपत्रपुष्पाक्षतां समर्पयामि धूपमाग्रापयामि साक्षात् दीपं दर्शयामि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि नैवेद्यं प्रोक्षापृहज्या पुण्डरीकाक्षाय नमः यज्ञोपिताधिष्ठान देवताभ्यो नमः श्राद्धं कदलीफलं निवेदयामि ओम प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा मध्ये मध्ये पानीयं समर्पयामि अमृताभिधानं सस्सं प्रक्षालयामि पादं प्रक्षालयामि शुद्धाचमनीयं समर्पयामि मनोन्मनाय नमः ताम्बूलादि सर्वोपचारपूजां परिकल्पयामि तदङ्गा यज्ञोपवीतधारणं करिष्ये స్వామివారికి యజ్ఞోపవీత ధారణ జరుగుతోంది. అందరూ కూడా చూసి నమస్కారం చేసుకోవాలి. వరో ఆచమ్య ఆచమ్య ఓం కేశవాయ స్వాహ ఓం నారాయణాయ స్వాహ ఓం మాధవాయ స్వాహ అస్తం వృక్షాయ